ನಮಸ್ಕಾರ ಎಲ್ರಿಗೂ. ಆಷಾಢ ಮಾಸದ ಕೃಷ್ಣ ಪಕ್ಷದ ಭಾನುವಾರದ ಈ ದಿನ ಸುಕರ್ಮಾಯೋಗದಲ್ಲಿ ಸಂಕಷ್ಟಹರ ಚತುರ್ಥಿ ಬಂದಿದೆ. ಇಷ್ಟೇ ಅಲ್ಲದೆ ಇವತ್ತು ಪೂರ್ವಾಭಾದ್ರ ನಕ್ಷತ್ರ ಮತ್ತು ಉತ್ತರಾಭಾದ್ರ ನಕ್ಷತ್ರಗಳು ಕೂಡ ಒಟ್ಟಿಗೆ ಬಂದಿವೆ. ಈ ಕಾರಣದಿಂದ ಇವತ್ತು ನಾವು ಮುದ್ಗಲ ಪುರಾಣದಿಂದ ತೆಗೆದುಕೊಂಡಿರುವ ಒಂದು ಶಕ್ತಿಶಾಲಿ ಮಂತ್ರವನ್ನು ಕೇಳುವ. ಈ ಮಂತ್ರವನ್ನು ಭಕ್ತಿಯಿಂದ ಇವತ್ತು ಪೂರ್ತಿ 108 ಬಾರಿ ಕೇಳಿದ್ರೆ ಧರ್ಮಸಂಗತ ಕೋರಿಕೆಗಳು ಈಡೇರುತ್ತವೆ, ಕೆಲಸ ಪೂರ್ತಿಯ ದಾರಿಯಲ್ಲಿ ಬರುವ ಅಡೆತಡೆಗಳು ದೂರವಾಗುತ್ತವೆ, ಮನಸ್ಸಿನ ಕಿರಿಕಿರಿಗಳು ನಾಶವಾಗುತ್ತವೆ, ಸಂಪತ್ತಿನ ಕೊರತೆ ದೂರವಾಗುತ್ತದೆ, ಪಾಪಕರ್ಮಗಳು ನಾಶವಾಗುತ್ತವೆ, ಸಂಕಟಗಳಿಂದ ರಕ್ಷಣೆ ದೊರೆಯುತ್ತದೆ, ಜ್ಞಾನ ವೃದ್ಧಿಯಾಗುತ್ತದೆ ಮತ್ತು ಭಯ ಹಾಗೂ ರೋಗದಿಂದ ಮುಕ್ತಿ ಸಿಗುತ್ತದೆ. ಇವತ್ತು ಪೂರ್ವಾಭಾದ್ರ ನಕ್ಷತ್ರ ಇರುವುದರಿಂದ ಈ ನಕ್ಷತ್ರದ ಬಗ್ಗೆ ಸ್ವಲ್ಪ ತಿಳ್ಕೊಳ್ವ. ಪೂರ್ವಾಭಾದ್ರ ನಕ್ಷತ್ರದ ಅಧಿಪತಿ ದೇವರು ಅಜ ಏಕಪಾದ ದೇವರು. ಅಜ ಏಕಪಾದ ದೇವರು ಶಿವದೇವರ ರೂಪ ಮತ್ತು ಅವರಿಗೆ ಒಂದು ಕಾಲು ಇದೆ. ಹಿಂದಿನ ವಿಡಿಯೋದಲ್ಲಿ ನಾನು ಕೇಳಿದ ಪ್ರಶ್ನೆ ಗಾಯತ್ರಿ ತಾಯಿಗೆ ಎಷ್ಟು ಕೈಗಳಿವೆ ಎಂದು. ಈ ಪ್ರಶ್ನೆಗೆ ಸರಿಯುತ್ತರ ಸಿ 10. ಸರಿಯುತ್ತರ ಕೊಟ್ಟವರಲ್ಲಿ ಒಬ್ಬರ ಹೆಸರು ಶಶಿ ಶೆಟ್ಟಿ. ಶಶಿ ಶೆಟ್ಟಿಯವರೇ, ಭಕ್ತಿ ಮಾಡುವುದನ್ನು ಬಿಡಬೇಡಿ ಅಂತ ಹೇಳ್ತಾ ಇವತ್ತಿನ ಪ್ರಶ್ನೆಯನ್ನು ನೋಡುವ. ಪೂರ್ವಾಭಾದ್ರ ನಕ್ಷತ್ರಕ್ಕೆ ಎಷ್ಟು ಮುಖಗಳಿವೆ? ಎ 1, ಬಿ 2, ಸಿ 3, ಡಿ 4. ಈ ಪ್ರಶ್ನೆಗೆ ಸರಿಯುತ್ತರ ಕೊಟ್ಟವರಲ್ಲಿ ಒಬ್ಬರ ಹೆಸರನ್ನು ನಾಳಿನ ವಿಡಿಯೋದಲ್ಲಿ ಹೇಳ್ತೇನೆ. ಬನ್ನಿ, ಈಗ ಈ ಶಕ್ತಿಶಾಲಿ ಸಂಕಷ್ಟಹರ ಚತುರ್ಥಿ ಮಂತ್ರವನ್ನು 108 ಬಾರಿ ಭಕ್ತಿಯಿಂದ ಕೇಳುವ. ಅದಕ್ಕಿಂತ ಮುಂಚೆ ಓಂ ಗಣನಾಯಕಾಯ ನಮಃ ಎಂದು ಕಮೆಂಟ್ ಮಾಡಿ. ಚಾನಲಿಗೆ ಹೊಸಬ್ರಾಗಿದ್ರೆ ಚಾನಲನ್ನು ಸಬ್ಸ್ಕ್ರೈಬ್ ಮಾಡಿ, ಹತ್ತಿರ ಇರುವ ಬೆಲ್ ಬಟನ್ ಪ್ರೆಸ್ ಮಾಡಿ, ಆಲ್ ಅನ್ನುವ ಆಪ್ಷನ್ ಅನ್ನು ಸೆಲೆಕ್ಟ್ ಮಾಡಿ. ಸರ್ವಾಂತರ್ಗತಜಂ ಪಾಪಂ ನಶ್ಯತಿ ಗಣನಾತಿಗಂ ಸಾಂಸರ್ಗಿಕೇಣ ಯತ್ಕರ್ಮ ಗಣೇಶಾಯ ಸಮರ್ಪಯೇ. ಗಣೇಶಪಾದತೀರ್ಥಸ್ಯ ಮಸ್ತಕೆ ಧಾರಣಾತ್ ಕಿಲ ಸರ್ವಾಂತರ್ಗತಜಂ ಪಾಪಂ ನಶ್ಯತಿ ಗಣನಾತಿಗಂ ಸಾಂಸರ್ಗಿಕೇಣ ಯತ್ಕರ್ಮ ಗಣೇಶಾಯ ಸಮರ್ಪಯೇ. ಗಣೇಶಪಾದತೀರ್ಥಸ್ಯ ಮಸ್ತಕೆ ಧಾರಣಾತ್ ಕಿಲ ಸರ್ವಾಂತರ್ಗತಜಂ ಪಾಪಂ ನಶ್ಯತಿ ಗಣನಾತಿಗಂ ಸಾಂಸರ್ಗಿಕೇಣ ಯತ್ಕರ್ಮ ಗಣೇಶಾಯ ಸಮರ್ಪಯೇ. ಗಣೇಶಪಾದತೀರ್ಥಸ್ಯ ಮಸ್ತಕೆ ಧಾರಣಾತ್ ಕಿಲ ಸರ್ವಾಂತರ್ಗತಜಂ ಪಾಪಂ ನಶ್ಯತಿ ಗಣನಾತಿಗಂ ಸಾಂಸರ್ಗಿಕೇಣ ಯತ್ಕರ್ಮ ಗಣೇಶಾಯ ಸಮರ್ಪಯೇ. ಗಣೇಶಪಾದತೀರ್ಥಸ್ಯ ಮಸ್ತಕೆ ಧಾರಣಾತ್ ಕಿಲ ಸರ್ವಾಂತರ್ಗತಜಂ ಪಾಪಂ ನಶ್ಯತಿ ಗಣನಾತಿಗಂ ಸಾಂಸರ್ಗಿಕೇಣ ಯತ್ಕರ್ಮ ಗಣೇಶಾಯ ಸಮರ್ಪಯೇ. ಗಣೇಶಪಾದತೀರ್ಥಸ್ಯ ಮಸ್ತಕೆ ಧಾರಣಾತ್ ಕಿಲ ಸರ್ವಾಂತರ್ಗತಜಂ ಪಾಪಂ ನಶ್ಯತಿ ಗಣನಾತಿಗಂ ಸಾಂಸರ್ಗಿಕೇಣ ಯತ್ಕರ್ಮ ಗಣೇಶಾಯ ಸಮರ್ಪಯೇ. ಗಣೇಶಪಾದತೀರ್ಥಸ್ಯ ಮಸ್ತಕೆ ಧಾರಣಾತ್ ಕಿಲ ಸರ್ವಾಂತರ್ಗತಜಂ ಪಾಪಂ ನಶ್ಯತಿ ಗಣನಾತಿಗಂ ಸಾಂಸರ್ಗಿಕೇಣ ಯತ್ಕರ್ಮ ಗಣೇಶಾಯ ಸಮರ್ಪಯೇ. ಗಣೇಶಪಾದತೀರ್ಥಸ್ಯ ಮಸ್ತಕೆ ಧಾರಣಾತ್ ಕಿಲ. सर्वान्तर्गतजं पापं नश्यति गणनातिगम्। सांसर्गिकेण यत्कर्म गणेशाय समर्पये। गणेशपादतीर्थस्य मस्तके धारणात् किल सर्वान्तर्गतजं पापं नश्यति गणनातिगम्। सांसर्गिकेण यत्कर्म गणेशाय समर्पये। गणेशपादतीर्थस्य मस्तके धारणात् किल सर्वान्तर्गतजं पापं नश्यति गणनातिगम्। सांसर्गिकेण यत्कर्म गणेशाय समर्पये। गणेशपादतीर्थस्य मस्तके धारणात् किल सर्वान्तर्गतजं पापं नश्यति गणनातिगम्। सांसर्गिकेण यत्कर्म गणेशाय समर्पये। गणेशपादतीर्थस्य मस्तके धारणात् किल सर्वान्तर्गतजं पापं नश्यति गणनातिगम्। सांसर्गिकेण यत्कर्म गणेशाय समर्पये। गणेशपादतीर्थस्य मस्तके धारणात् किल सर्वान्तर्गतजं पापं नश्यति गणनातिगम्। सांसर्गिकेण यत्कर्म गणेशाय समर्पये। गणेशपादतीर्थस्य मस्तके धारणात् किल सर्वान्तर्गतजं पापं नश्यति गणनातिगम्। सांसर्गिकेण यत्कर्म गणेशाय समर्पये। गणेशपादतीर्थस्य मस्तके धारणात् किल सर्वान्तर्गतजं पापं नश्यति गणनातिगम्। सांसर्गिकेण यत्कर्म गणेशाय समर्पये। गणेशपादतीर्थस्य मस्तके धारणात् किल सर्वान्तर्गतजं पापं नश्यति गणनातिगम्। सांसर्गिकेण यत्कर्म गणेशाय समर्पये। गणेशपादतीर्थस्य मस्तके धारणात् किल सर्वान्तर्गतजं पापं नश्यति गणनातिगम्। सांसर्गिकेण यत्कर्म गणेशाय समर्पये। गणेशपादतीर्थस्य मस्तके धारणात् किल सर्वान्तर्गतजं पापं नश्यति गणनातिगम्। सांसर्गिकेण यत्कर्म गणेशाय समर्पये। गणेशपादतीर्थस्य मस्तके धारणात् किल सर्वान्तर्गतजं पापं नश्यति गणनातिगम्। सांसर्गिकेण यत्कर्म गणेशाय समर्पये। गणेशपादतीर्थस्य मस्तके धारणात् किल सर्वान्तर्गतजं पापं नश्यति गणनातिगम्। सांसर्गिकेण यत्कर्म गणेशाय समर्पये। गणेशपादतीर्थस्य मस्तके धारणात् किल सर्वान्तर्गतजं पापं नश्यति गणनातिगम्। सांसर्गिकेण यत्कर्म गणेशाय समर्पये। गणेशपादतीर्थस्य मस्तके धारणात् किल। सर्वान्तर्गतजं पापं नश्यति गणनातिगम्। सांसर्गिकेण यत्कर्म गणेशाय समर्पये। गणेशपादतीर्थस्य मस्तके धारणात् किल। सर्वान्तर्गतजं पापं नश्यति गणनातिगम्। सांसर्गिकेण यत्कर्म गणेशाय समर्पये। गणेशपादतीर्थस्य मस्तके धारणात् किल। सर्वान्तर्गतजं पापं नश्यति गणनातिगम्। सांसर्गिकेण यत्कर्म गणेशाय समर्पये। गणेशपादतीर्थस्य मस्तके धारणात् किल। सर्वान्तर्गतजं पापं नश्यति गणनातिगम्। सांसर्गिकेण यत्कर्म गणेशाय समर्पये। गणेशपादतीर्थस्य मस्तके धारणात् किल। सर्वान्तर्गतजं पापं नश्यति गणनातिगम्। सांसर्गिकेण यत्कर्म गणेशाय समर्पये। गणेशपादतीर्थस्य मस्तके धारणात् किल। सर्वान्तर्गतजं पापं नश्यति गणनातिगम्। सांसर्गिकेण यत्कर्म गणेशाय समर्पये। गणेशपादतीर्थस्य मस्तके धारणात् किल। सर्वान्तर्गतजं पापं नश्यति गणनातिगम्। सांसर्गिकेण यत्कर्म गणेशाय समर्पये। गणेशपादतीर्थस्य मस्तके धारणात् किल। सर्वान्तर्गतजं पापं नश्यति गणनातिगम्। सांसर्गिकेण यत्कर्म गणेशाय समर्पये। गणेशपादतीर्थस्य मस्तके धारणात् किल। सर्वान्तर्गतजं पापं नश्यति गणनातिगम्। सांसर्गिकेण यत्कर्म गणेशाय समर्पये। गणेशपादतीर्थस्य मस्तके धारणात् किल। सर्वान्तर्गतजं पापं नश्यति गणनातिगम्। सांसर्गिकेण यत्कर्म गणेशाय समर्पये। गणेशपादतीर्थस्य मस्तके धारणात् किल। सर्वान्तर्गतजं पापं नश्यति गणनातिगम्। सांसर्गिकेण यत्कर्म गणेशाय समर्पये। गणेशपादतीर्थस्य मस्तके धारणात् किल। सर्वान्तर्गतजं पापं नश्यति गणनातिगम्। सांसर्गिकेण यत्कर्म गणेशाय समर्पये। गणेशपादतीर्थस्य मस्तके धारणात् किल। सर्वान्तर्गतजं पापं नश्यति गणनातिगम्। सांसर्गिकेण यत्कर्म गणेशाय समर्पये। गणेशपादतीर्थस्य मस्तके धारणात् किल। सर्वान्तर्गतजं पापं नश्यति गणनातिगम्। सांसर्गिकेण यत्कर्म गणेशाय समर्पये। गणेशपादतीर्थस्य मस्तके धारणात् किल। सर्वान्तर्गतजं पापं नश्यति गणनातिगम्। सांसर्गिकेण यत्कर्म गणेशाय समर्पये। गणेशपादतीर्थस्य मस्तके धारणात् किल सर्वान्तर्गतजं पापं नश्यति गणनातिगम्। सांसर्गिकेण यत्कर्म गणेशाय समर्पये। गणेशपादतीर्थस्य मस्तके धारणात् किल सर्वान्तर्गतजं पापं नश्यति गणनातिगम्। सांसर्गिकेण यत्कर्म गणेशाय समर्पये। गणेशपादतीर्थस्य मस्तके धारणात् किल सर्वान्तर्गतजं पापं नश्यति गणनातिगम्। सांसर्गिकेण यत्कर्म गणेशाय समर्पये। गणेशपादतीर्थस्य मस्तके धारणात् किल सर्वान्तर्गतजं पापं नश्यति गणनातिगम्। सांसर्गिकेण यत्कर्म गणेशाय समर्पये। गणेशपादतीर्थस्य मस्तके धारणात् किल सर्वान्तर्गतजं पापं नश्यति गणनातिगम्। सांसर्गिकेण यत्कर्म गणेशाय समर्पये। गणेशपादतीर्थस्य मस्तके धारणात् किल सर्वान्तर्गतजं पापं नश्यति गणनातिगम्। सांसर्गिकेण यत्कर्म गणेशाय समर्पये। गणेशपादतीर्थस्य मस्तके धारणात् किल सर्वान्तर्गतजं पापं नश्यति गणनातिगम्। सांसर्गिकेण यत्कर्म गणेशाय समर्पये। गणेशपादतीर्थस्य मस्तके धारणात् किल सर्वान्तर्गतजं पापं नश्यति गणनातिगम्। सांसर्गिकेण यत्कर्म गणेशाय समर्पये। गणेशपादतीर्थस्य मस्तके धारणात् किल सर्वान्तर्गतजं पापं नश्यति गणनातिगम्। सांसर्गिकेण यत्कर्म गणेशाय समर्पये। गणेशपादतीर्थस्य मस्तके धारणात् किल सर्वान्तर्गतजं पापं नश्यति गणनातिगम्। सांसर्गिकेण यत्कर्म गणेशाय समर्पये। गणेशपादतीर्थस्य मस्तके धारणात् किल सर्वान्तर्गतजं पापं नश्यति गणनातिगम्। सांसर्गिकेण यत्कर्म गणेशाय समर्पये। गणेशपादतीर्थस्य मस्तके धारणात् किल सर्वान्तर्गतजं पापं नश्यति गणनातिगम्। सांसर्गिकेण यत्कर्म गणेशाय समर्पये। गणेशपादतीर्थस्य मस्तके धारणात् किल सर्वान्तर्गतजं पापं नश्यति गणनातिगम्। सांसर्गिकेण यत्कर्म गणेशाय समर्पये। गणेशपादतीर्थस्य मस्तके धारणात् किल। सर्वान्तर्गतजं पापं नश्यति गणनातिगम्। सांसर्गिकेण यत्कर्म गणेशाय समर्पये। गणेशपादतीर्थस्य मस्तके धारणात् किल सर्वान्तर्गतजं पापं नश्यति गणनातिगम्। सांसर्गिकेण यत्कर्म गणेशाय समर्पये। गणेशपादतीर्थस्य मस्तके धारणात् किल सर्वान्तर्गतजं पापं नश्यति गणनातिगम्। सांसर्गिकेण यत्कर्म गणेशाय समर्पये। गणेशपादतीर्थस्य मस्तके धारणात् किल सर्वान्तर्गतजं पापं नश्यति गणनातिगम्। सांसर्गिकेण यत्कर्म गणेशाय समर्पये। गणेशपादतीर्थस्य मस्तके धारणात् किल सर्वान्तर्गतजं पापं नश्यति गणनातिगम्। सांसर्गिकेण यत्कर्म गणेशाय समर्पये। गणेशपादतीर्थस्य मस्तके धारणात् किल सर्वान्तर्गतजं पापं नश्यति गणनातिगम्। सांसर्गिकेण यत्कर्म गणेशाय समर्पये। गणेशपादतीर्थस्य मस्तके धारणात् किल सर्वान्तर्गतजं पापं नश्यति गणनातिगम्। सांसर्गिकेण यत्कर्म गणेशाय समर्पये। गणेशपादतीर्थस्य मस्तके धारणात् किल सर्वान्तर्गतजं पापं नश्यति गणनातिगम्। सांसर्गिकेण यत्कर्म गणेशाय समर्पये। गणेशपादतीर्थस्य मस्तके धारणात् किल सर्वान्तर्गतजं पापं नश्यति गणनातिगम्। सांसर्गिकेण यत्कर्म गणेशाय समर्पये। गणेशपादतीर्थस्य मस्तके धारणात् किल सर्वान्तर्गतजं पापं नश्यति गणनातिगम्। सांसर्गिकेण यत्कर्म गणेशाय समर्पये। गणेशपादतीर्थस्य मस्तके धारणात् किल सर्वान्तर्गतजं पापं नश्यति गणनातिगम्। सांसर्गिकेण यत्कर्म गणेशाय समर्पये। गणेशपादतीर्थस्य मस्तके धारणात् किल सर्वान्तर्गतजं पापं नश्यति गणनातिगम्। सांसर्गिकेण यत्कर्म गणेशाय समर्पये। गणेशपादतीर्थस्य मस्तके धारणात् किल सर्वान्तर्गतजं पापं नश्यति गणनातिगम्। सांसर्गिकेण यत्कर्म गणेशाय समर्पये। गणेशपादतीर्थस्य मस्तके धारणात् किल सर्वान्तर्गतजं पापं नश्यति गणनातिगम्। सांसर्गिकेण यत्कर्म गणेशाय समर्पये। गणेशपादतीर्थस्य मस्तके धारणात् किल। सर्वान्तर्गतजं पापं नश्यति गणनातिगम्। सांसर्गिकेण यत्कर्म गणेशाय समर्पये। गणेशपादतीर्थस्य मस्तके धारणात् किल। सर्वान्तर्गतजं पापं नश्यति गणनातिगम्। सांसर्गिकेण यत्कर्म गणेशाय समर्पये। गणेशपादतीर्थस्य मस्तके धारणात् किल। सर्वान्तर्गतजं पापं नश्यति गणनातिगम्। सांसर्गिकेण यत्कर्म गणेशाय समर्पये। गणेशपादतीर्थस्य मस्तके धारणात् किल। सर्वान्तर्गतजं पापं नश्यति गणनातिगम्। सांसर्गिकेण यत्कर्म गणेशाय समर्पये। गणेशपादतीर्थस्य मस्तके धारणात् किल। सर्वान्तर्गतजं पापं नश्यति गणनातिगम्। सांसर्गिकेण यत्कर्म गणेशाय समर्पये। गणेशपादतीर्थस्य मस्तके धारणात् किल। सर्वान्तर्गतजं पापं नश्यति गणनातिगम्। सांसर्गिकेण यत्कर्म गणेशाय समर्पये। गणेशपादतीर्थस्य मस्तके धारणात् किल। सर्वान्तर्गतजं पापं नश्यति गणनातिगम्। सांसर्गिकेण यत्कर्म गणेशाय समर्पये। गणेशपादतीर्थस्य मस्तके धारणात् किल। सर्वान्तर्गतजं पापं नश्यति गणनातिगम्। सांसर्गिकेण यत्कर्म गणेशाय समर्पये। गणेशपादतीर्थस्य मस्तके धारणात् किल। सर्वान्तर्गतजं पापं नश्यति गणनातिगम्। सांसर्गिकेण यत्कर्म गणेशाय समर्पये। गणेशपादतीर्थस्य मस्तके धारणात् किल। सर्वान्तर्गतजं पापं नश्यति गणनातिगम्। सांसर्गिकेण यत्कर्म गणेशाय समर्पये। गणेशपादतीर्थस्य मस्तके धारणात् किल। सर्वान्तर्गतजं पापं नश्यति गणनातिगम्। सांसर्गिकेण यत्कर्म गणेशाय समर्पये। गणेशपादतीर्थस्य मस्तके धारणात् किल। सर्वान्तर्गतजं पापं नश्यति गणनातिगम्। सांसर्गिकेण यत्कर्म गणेशाय समर्पये। गणेशपादतीर्थस्य मस्तके धारणात् किल। सर्वान्तर्गतजं पापं नश्यति गणनातिगम्। सांसर्गिकेण यत्कर्म गणेशाय समर्पये। गणेशपादतीर्थस्य मस्तके धारणात् किल। सर्वान्तर्गतजं पापं नश्यति गणनातिगम्। सांसर्गिकेण यत्कर्म गणेशाय समर्पये। गणेशपादतीर्थस्य मस्तके धारणात् किल सर्वान्तर्गतजं पापं नश्यति गणनातिगं। सांसर्गिकेण यत्कर्म गणेशाय समर्पये। गणेशपादतीर्थस्य मस्तके धारणात् किल सर्वान्तर्गतजं पापं नश्यति गणनातिगं। सांसर्गिकेण यत्कर्म गणेशाय समर्पये। गणेशपादतीर्थस्य मस्तके धारणात् किल सर्वान्तर्गतजं पापं नश्यति गणनातिगं। सांसर्गिकेण यत्कर्म गणेशाय समर्पये। गणेशपादतीर्थस्य मस्तके धारणात् किल सर्वान्तर्गतजं पापं नश्यति गणनातिगं। सांसर्गिकेण यत्कर्म गणेशाय समर्पये। गणेशपादतीर्थस्य मस्तके धारणात् किल सर्वान्तर्गतजं पापं नश्यति गणनातिगं। सांसर्गिकेण यत्कर्म गणेशाय समर्पये। गणेशपादतीर्थस्य मस्तके धारणात् किल सर्वान्तर्गतजं पापं नश्यति गणनातिगं। सांसर्गिकेण यत्कर्म गणेशाय समर्पये। गणेशपादतीर्थस्य मस्तके धारणात् किल सर्वान्तर्गतजं पापं नश्यति गणनातिगं। सांसर्गिकेण यत्कर्म गणेशाय समर्पये। गणेशपादतीर्थस्य मस्तके धारणात् किल सर्वान्तर्गतजं पापं नश्यति गणनातिगं। सांसर्गिकेण यत्कर्म गणेशाय समर्पये। गणेशपादतीर्थस्य मस्तके धारणात् किल सर्वान्तर्गतजं पापं नश्यति गणनातिगं। सांसर्गिकेण यत्कर्म गणेशाय समर्पये। गणेशपादतीर्थस्य मस्तके धारणात् किल सर्वान्तर्गतजं पापं नश्यति गणनातिगं। सांसर्गिकेण यत्कर्म गणेशाय समर्पये। गणेशपादतीर्थस्य मस्तके धारणात् किल सर्वान्तर्गतजं पापं नश्यति गणनातिगं। सांसर्गिकेण यत्कर्म गणेशाय समर्पये। गणेशपादतीर्थस्य मस्तके धारणात् किल सर्वान्तर्गतजं पापं नश्यति गणनातिगं। सांसर्गिकेण यत्कर्म गणेशाय समर्पये। गणेशपादतीर्थस्य मस्तके धारणात् किल सर्वान्तर्गतजं पापं नश्यति गणनातिगं। सांसर्गिकेण यत्कर्म गणेशाय समर्पये। गणेशपादतीर्थस्य मस्तके धारणात् किल सर्वान्तर्गतजं पापं नश्यति गणनातिगं। सांसर्गिकेण यत्कर्म। यत्कर्मा गणेशाय समर्पये। गणेशपादतीर्थस्य मस्तके धारणात् किल सर्वान्तर्गतजं पापं नश्यति गणनातिगम्। सांसर्गिकेण यत्कर्मा गणेशाय समर्पये। गणेशपादतीर्थस्य मस्तके धारणात् किल सर्वान्तर्गतजं पापं नश्यति गणनातिगम्। सांसर्गिकेण यत्कर्मा गणेशाय समर्पये। गणेशपादतीर्थस्य मस्तके धारणात् किल सर्वान्तर्गतजं पापं नश्यति गणनातिगम्। सांसर्गिकेण यत्कर्मा गणेशाय समर्पये। गणेशपादतीर्थस्य मस्तके धारणात् किल सर्वान्तर्गतजं पापं नश्यति गणनातिगम्। सांसर्गिकेण यत्कर्मा गणेशाय समर्पये। गणेशपादतीर्थस्य मस्तके धारणात् किल सर्वान्तर्गतजं पापं नश्यति गणनातिगम्। सांसर्गिकेण यत्कर्मा गणेशाय समर्पये। गणेशपादतीर्थस्य मस्तके धारणात् किल सर्वान्तर्गतजं पापं नश्यति गणनातिगम्। सांसर्गिकेण यत्कर्मा गणेशाय समर्पये। गणेशपादतीर्थस्य मस्तके धारणात् किल सर्वान्तर्गतजं पापं नश्यति गणनातिगम्। सांसर्गिकेण यत्कर्मा गणेशाय समर्पये। गणेशपादतीर्थस्य मस्तके धारणात् किल सर्वान्तर्गतजं पापं नश्यति गणनातिगम्। सांसर्गिकेण यत्कर्मा गणेशाय समर्पये। गणेशपादतीर्थस्य मस्तके धारणात् किल सर्वान्तर्गतजं पापं नश्यति गणनातिगम्। सांसर्गिकेण यत्कर्मा गणेशाय समर्पये। गणेशपादतीर्थस्य मस्तके धारणात् किल सर्वान्तर्गतजं पापं नश्यति गणनातिगम्। सांसर्गिकेण यत्कर्मा गणेशाय समर्पये। गणेशपादतीर्थस्य मस्तके धारणात् किल सर्वान्तर्गतजं पापं नश्यति गणनातिगम्। सांसर्गिकेण यत्कर्मा गणेशाय समर्पये। गणेशपादतीर्थस्य मस्तके धारणात् किल सर्वान्तर्गतजं पापं नश्यति गणनातिगम्। सांसर्गिकेण यत्कर्मा गणेशाय समर्पये। गणेशपादतीर्थस्य मस्तके धारणात् किल सर्वान्तर्गतजं पापं नश्यति गणनातिगम्। सांसर्गिकेण यत्कर्मा गणेशाय समर्पये। गणेशपादतीर्थस्य मस्तके धारणात् किल सर्वान्तर्गतजं पापं नश्यति गणनातिगम्। सांसर्गिकेण यत्कर्म गणेशाय समर्पये। गणेशपादतीर्थस्य मस्तके धारणात् किल। सर्वान्तर्गतजं पापं नश्यति गणनातिगम्। सांसर्गिकेण यत्कर्म गणेशाय समर्पये। गणेशपादतीर्थस्य मस्तके धारणात् किल। सर्वान्तर्गतजं पापं नश्यति गणनातिगम्। सांसर्गिकेण यत्कर्म गणेशाय समर्पये। गणेशपादतीर्थस्य मस्तके धारणात् किल। सर्वान्तर्गतजं पापं नश्यति गणनातिगम्। सांसर्गिकेण यत्कर्म गणेशाय समर्पये। गणेशपादतीर्थस्य मस्तके धारणात् किल।